ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा श्री ह्रीं क्लीं ग्लौं गणपतये निर्माणय स्वाहा स्वाहा श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा ओम श्री ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं शमानय स्वाहा स्वाहा प्रतिष्ठापना सिद्ध्यर्थे इंद्र चैतन्यता सिद्धिरस्तु अवभं करिष्ये प्रतिष्ठावर्तमान वेशनं समर्थिं जायने सुविदारधेना देवय धुमरान पश्यन् स्वाहा ओम सत्येन प्रतिष्ठावर्तमान वेशनं समर्थिं जायने सुविदारधेना देवय धुमरान पश्यन् स्वाहा ओम सत्येन प्रतिष्ठावर्तमान वेशनं समर्थिं जायने सुविदारधेना देवय धुमरान पश्यन् स्वाहा ओम भक्तिं अनन्येन वदमान वेशनं समर्थिं जायने सुविदारधेना देवय धुमरान पश्यन् स्वाहा रुद्राज प्रदेश से मीनुष्टमाज तव्य से भोजन संतमोदे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा ओम आप्याय स्वसमेत देव विश्वदस्व वंशजं भवावाज संघे स्वाहा गौरी विमाय सल्यान क्षत्रियकपदे द्विपदे साधुष्पदे सिद्धद्रुतः संवत्सरो विश्ववर्णैः नित्यास्ते रुदरास्तव सुब्रह्मण्यों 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 स्वाहा इंद्रायाः सहस्रेक अग्निर्विभ्राजपदः वायुर्जगत्पदः संवत्सरं विश्ववर्णैः नित्यास्ते रुद्रास्तव सुब्रह्मण्यों सुब्रह्मण्यों स्वाहा कालेरत्वमापन्नैः इंद्रायाः सहस्रजगो अग्निर्विभ्राजपदः
वायुष्पतिसिकध्रुवः संवत्सरोऽपि शोभरणैः नित्यास्ते नतरास्तव सुब्रह्मण्यों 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 स्वाहा काले विहरितमापन्नैः इंद्रायादि सहस्रेत अग्निरुद्राष्टमधुरः वायुष्पतिसिकध्रुवः संवत्सरोऽपि शोभरणैः नित्यास्ते नतरास्तव सुब्रह्मण्यों सुब्रह्मण्यों स्वाहा निवृष्मैर समायुधैः कालैर्हरित्वमापन्नैः इंद्रायादि सहस्रयुगो अग्निर्बिभ्राष्टिवसनः वायुष्वेतसिकध्रुवः संवत्सरो विशोवर्मैः नित्यास्ते रुदरास्तव सुब्रह्मण्यों सुब्रह्मण्यों स्वाहा तत्पुरुषाय श्रीवल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यै नमः तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा सर्वतो भद्रमण्डल देवता सुब्रह्मण्येश्वर प्राप्त्यर्थम् आज्य पूर्णाहुतिं घोष्ये द्वादशवारमाज्यं गृहीत्वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादशवारमाज्यं गृहीत्वा तिष्ठन् ॐ सप्तदे अग्ने समिधः सप्तजिह्वा सप्तऋषयः सप्तधः प्रजाने सप्तहोत्राः सप्तधात्मा दिशन्ति सप्तयोनिरापुरस्वा भूतेन स्वाहा अग्नये सप्तहोत्रैरं नमः गन्धानि पञ्चोपचार पूजान् समर्पयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि स्नानं समर्पयामि पादयोः वाक्यं समर्पयामि हस्तयोः वाक्यं समर्पयामि मुखे शुद्धाचमनीं समर्पयामि स्नानम् आपोहिष्ठापयो भवस्तान भोज्यं दधातना बहिर्णानि चक्षुरेजो श्रीमता भोरहस्तस्य भागे देहनः कुशलीरव भाद्रः स्वाहानं नमामः आपो जनयथा जनः स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीं समर्पयामि वस्त्रोपस्नानं ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय वरदाय नमः मध्यमाय ब्रह्माय नमः दशन्याय बुद्धियाय नमः स्वाध्याय प्रति सर्याय नमः औजाम्याय दक्षेम्याय नमः कर्याय कल्याय नमः स्तोत्याय नमः धान्याय नमः अन्याय जगत्याय नमः सर्वाय प्रति सर्वाय नमः आयुधेनाय दाशुधाय नमः विष्णुराय नमः अभिनये नमः वर्मिने नमः वदिने नमः बिल्मिने नमः ज्योतिष्ठमे प्राणस्थमे
अक्षदान् समर्पयामि उपवेदार्थमक्षदान् समर्पयामि गन्धद्वारान् दुरादर्शां नित्यपुष्टाङ्गलेशने ईश्वरे भूतान् समर्पयामि गन्धस्वाहचन्द्रनार्थमक्षदान् समर्पयामि भवे परिजयद्वाहं ध्याया हेतुं परिपाठमानः स्वामैनान् भूतान् गुणान् संवर्पारि विश्वरः गोविदासदेवालये रागाया सरस्वती समर्पयामि पुष्पयामि पराजने दोर्वारोहन्त पुष्पिने कुण्डलीकानि समुद्रस्य गुहारिणे स्कन्दाय नमः गुहाय नमः षण्मुखाय नमः पाणित्रसुताय नमः प्रभवे नमः पिङ्गलाय नमः कृत्तिकासूरवे नमः शिवाहाय नमः द्विषन्नेत्राय नमः द्विषद्भुजाय नमः शक्तिवाहनाय नमः शूलपाणये नमः शक्तिवानिने नमः विष्णुवल्लभाय नमः शिवविष्टाय नमः अम्बिकानाथाय नमः श्रीकण्ठाय नमः उग्राय नमः कपालने नमः कामारणे नमः अन्धकासुरसूदनाय नमः गङ्गाधराय नमः पिङ्गलाक्षाय नमः कृत्तिकासूरवे नमः मृत्युजाय नमः श्रीवल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमो नमः गौरी काले हैमवतेश्वरे शिवा भवानी रुद्राणी सर्वाणी सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका आर्या दाक्षायणी शैवा गिरिजा ह्रीङ्कारासनगर्भिता नलशिखां सौक्लीं कलां बिभ्रतीं सौवर्णां वरधारिणीं वरसुधां धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमं कुशधरां स्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात् परकलां श्रीचक्रसंसारिणीं नमो देव्यै महादेव्यै शिवायै शततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणवास्पृताः नानाविधविचित्रपरिमलपत्रपुष्पाणि समर्पयामि धूपं वनस्पतिर्धूपैर्नानागन्धैः सुगन्धितः सर्वदेवानां भूपोऽयं प्रभुक्षणयन्त्रमूर्तिदेवताभ्यो नमः आग्रापयामि प्रत्यक्षजगज्योतिर्दीपं दर्शयामि धूमदीपान्तर्विषादिपुण्यं समर्पयामि जलादिवासांतर्गत इंद्रमूर्तिदेवताभ्यो नमः नारिकेलोपहारदाणिमे फल हिमफलनैवेद्यान् समर्पयामि ओम प्राणानि स्वाहा अपानानि स्वाहा ओम ज्ञानानि स्वाहा उदानानि स्वाहा ओम समानानि स्वाहा मध्ये मध्ये जगपाणिं समर्पयामि अमृताभिधानवसे पूर्व उत्तरं समर्पयामि हस्तभाजो प्रक्षालयामि चन्दनेन करोर्भक्तनो समर्पयामि अथ मङ्गलदेवाजनदेवो मंगलवाय घटमेन नमस्कारामि हर नमः पार्वती हर हर महादेव माता की जय गंगा महारानी की जय ब्रह्मण्येश्वर भगवान की जय चरणनिर्भवतिः एवं तदप्रतिष्ठति स्वाहा जिज्ञासि स्वाहा तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो शम्मुखं प्रचोदयात् पुरुषाय विद्महे
वेद आयतनवान् भवति निर्मा अपाभायतनम् आयतनवान् भवति अग्निरायतनं वेद आयतनवान् भवति होमाग्निरायतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति वायुर्वा अपाभायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति भो वै वायोरायतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति असौ वै तपन्नपायतनम् आयतनवान् भवति यो मुष्यदपद आयतनं वेद आयतनवान् भवति भो वा अमुष्यदपद आयतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति चन्द्रमा वा अपाभायतनम् आयतनवान् भवति चन्द्रमस आयतनं वेद आयतनवान् भवति भो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपाभायतनम् आयतनवान् भवति यो नक्षत्राणाभायतनं वेद आयतनवान् भवति भो वै नक्षत्राणाभायतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति पर्जन्यो वा अपाभायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति भो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योगायतनं वेद आयतनवान् भवति संवत्सरो वा अपाभायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति भो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योगायतनं प्रतिष्ठितां वेद तद्देव तिष्ठति किन्दद्विष्णोर्बलबाहुः आदीप्तिः किं परायणम् एको यद्धारयद्देवः यजतीरोदसे उभे राजाद्विष्णोर्बलबाहुः शरादीप्तिरुच्यते त्रिपदार्थारयद्देवः विष्णोरेकमुत्तमम् आतनुष्व प्रतनुष्व आदित्ये चन्द्रवर्णानां इतः सिद्धगु सूर्यगतो वाराधञ्जनजाग्रेऽग्न्यो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि कात्यायनाय विद्महे कन्याकुमारि धीमहि पुरुषाय विद्महे महासेनाय धीमहि తీసుకుంటే యంత్రాలను కేవలము అది యంత్రం పైన ముద్రిస్తారు స్టాంపు లాగా. కానీ ఈ రెండు యంత్రాలు కూడా చేతితో రాయించినాయండి. అది ఒక పీఠాధిపతి తెలంగాణలో ఉన్నారు. ఆ పీఠాధిపతి దగ్గర ఉండే ఆయన దగ్గర నుంచి ప్రత్యేకంగా మన కాంక్రీట్ ప్లాజా గురించి రెండు యంత్రాలను, సుబ్రహ్మణ్య స్వామి యంత్రము తర్వాత మైసమ్మ యంత్రాన్ని చేతితో చెక్కించి రాయించి తీసుకొచ్చిన యంత్రాలు అవి రెండు కూడా. అంటే దానికి ధర ఎక్కువ ఉంటుంది, అయినా సరే మన ప్లాజాలో ప్రతిష్ఠించాలని చెప్పి ఆ రెండు యంత్రాలను తీసుకొచ్చి ఈ యొక్క పూజలో పెట్టించారు. ఆ యంత్రం వల్ల ఆ దేవతామూర్తి గుడి కంటే ముఖ్యమైనది యంత్రం, మూర్తి కంటే ముఖ్యమైనది యంత్రం. అలాంటి యంత్రం ద్వారా ఆ దేవతామూర్తుల యొక్క ఆకర్షణ శక్తి అంటే రాగి పేరు ద్వారా బీజాక్షరాల ద్వారా ఆ దేవతామూర్తులు ఈ దేవాలయంలోకి ప్రవేశించి ఉంటారనమాట. ఎప్పుడైనా మన సెల్ ఫోన్ లో చూస్తే సిమ్ము లోపల రాగి గీతలు ఉంటాయి. అంటే రాగి రేపుకు విద్యుత్ ప్రసరణ అంటే ఆకర్షణ శక్తి ఎక్కువగా ఉంటుంది. అలాంటి రాగి రేకపోయినా బీజాక్షరాలు ముద్రలు వేయించి ఆ బీజాక్షరాల యొక్క యంత్రాలను ఈ దేవాలయంలో ప్రతిష్ఠించున్నారు. అలాంటి శక్తి మీ అందరికీ కలిగి ఆరోగ్యము, ఐశ్వర్యము,
సంపద కీర్తులు కలిగి ఉండాలని కోరుకుంటూ తీర్థ ప్రసాదన వితరణ జరుగుతుంది.